ॐ जामदग्न्याय विद्महे महावीराय धीमहि तन्नो परशुराम प्रचोदयात्। ॐ जामदग्न्याय विद्महे महावीराय धीमहि तन्नो परशुराम प्रचोदयात्। ॐ जामदग्न्याय विद्महे महावीराय धीमहि तन्नो परशुराम प्रचोदयात्। ॐ पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। नमो नमः। सम्माननीयाः सत्मार्ग प्रदर्शकाः जाज्वल्यमान नक्षत्रसमाः शोभिताः संस्कृत प्रेमिणः विश्व संस्कृत दिवसेस्मिन् अखिल विश्व ब्राह्मण हिन्दुत्व शक्ति मोर्चा ओडिशा पक्षतः सर्वेषां कृते सुस्वागतम् अभिनन्दनानि च। प्रिय बान्धवाः, भवन्तः जानन्ति श्रावणी पूर्णिमा रक्षाबन्धन दिवसः एव भवति अस्माकं विश्व संस्कृत दिवसः। अतः अस्मिन् पवित्र दिवसेस्मिन् अहं किञ्चित् वच्मि। संस्कृत भाषा अस्माकं देशस्य प्राचीनतमा भाषा अस्ति। सर्वे प्राचीनग्रन्थाः वेदाः च संस्कृत भाषायाम् एव अस्ति। प्राचीनकाले सर्वे भारतीयाः संस्कृत भाषया एव व्यवहारं कुर्वन्ति स्म। कालान्तरे विविधाः प्रान्तीयभाषाः प्रचलिताः अभवन्, किन्तु संस्कृतस्य महत्त्वम् अद्यापि अक्षुण्णं वर्तते। संस्कृत भाषा भारतस्य एकतायाः आधारः अस्ति। अस्य व्याकरणं तर्कसम्मतं सुनिश्चितं च अस्ति। संस्कृत भाषा पूर्णरूपेण वैज्ञानिक भाषा च अस्ति। अधुना कंप्यूटर अर्थात् संगणकस्य कृते संस्कृत भाषा अति उपयुक्तः अस्ति। संस्कृत भाषैव भारतस्य प्राणभूता भाषा अस्ति। संस्कृत भाषा विश्वस्य सर्वासु भाषासु प्राचीनतमा इति वयं जानीमः। अस्याः साहित्यम् अत्यन्तं समृद्धमस्ति। संस्कारस्य प्राचीनतमः ग्रन्थः संसारस्य प्राचीनतमः ग्रन्थः ऋग्वेदः, यजुर्वेदः, सामवेदः, अथर्ववेदः च एते चत्वारः वेदाः संस्कृत भाषायां विद्यते। अस्माकं संस्कृति संस्कृत भाषायाम् एव निहिता अस्ति। अतः यस्य संस्कृतस्य ज्ञानं न भवति तस्य भारतीयतायाः किमपि ज्ञानं नैव भविष्यति। भारतराष्ट्रस्य विभिन्नदेशेषु सांस्कृतिकदृष्ट्या ऐक्यसंरक्षणाय संस्कृतस्य महती आवश्यकता वर्तते। अतः श्लोकेऽस्मिन् लिखितमस्ति, पुरतः संस्कृतमे अस्तु, पुरतः संस्कृतमे अस्तु, वेदभाषास्ति संस्कृतम्, दक्षिणतश्च वामे तु सर्वत्रास्तु च संस्कृतम्, संस्कृतं देवभाषास्ति, वेदभाषास्ति संस्कृतम्, संस्कृतं ज्ञानभाषास्ति, ध्यानभाषास्ति संस्कृतम्, भाषस्य कालिदासस्य भवभूतेश्च भारवेः, दण्डिशूद्रकवाणानां काव्यभाषा हि संस्कृतम्, वेदान्तसिद्धान्त पुराणानां तथैव च मंत्राणां सर्वतन्त्राणां सूत्रभाषापि संस्कृतम्, संस्कृतं मातृभाषास्तु सर्वभाषास्तु संस्कृतम्, संस्कृतं जनभाषास्तु वन्दे संस्कृतमातरम्, संस्कृतं विश्वभाषास्तु
लोकभाषास्तु संस्कृतं, संस्कृतं मे भाषास्तु तर्कभाषास्तु संस्कृतम्। इदानीन्तन समाजे सर्वेषां मनसि एकैव प्रश्नः। इदानीन्तनः युगः वैज्ञानिकयुगः, आधुनिकयुगः च। अतः इदानीन्तनयुगे संस्कृतस्य पठनेन को वा लाभः? संस्कृते किं वा अस्ति इति बहवः न केवलं साधारणजनाः अपितु अथ च संस्कृतविद्यार्थिनः पृच्छन्ति। यद्यपि एषः प्रश्नः अज्ञानमूलः, तथापि एतस्य उत्तरं वक्तुम् असमर्थः संस्कृतछात्राः नतमस्तकाः भूत्वा तिष्ठन्ति। संस्कृते किं नास्ति इति प्रश्नस्य उत्तरं दातुं समर्थः न भवति संस्कृतछात्राणाम्। अतः एव संस्कृतस्य एतादृशी अवस्था। अद्यतन संस्कृतछात्रः शृगालपालितः सिंहशिशुः इव अस्ति। तस्य आत्मविस्मृतिः सञ्जाता अस्ति, स्वाभिमानः तस्मिन् नास्ति। वयं जानीमः संस्कृतभाषा भारतस्य आत्मा इव। यथा आत्माविहीने यथा शरीरस्य सता न दृश्यते, तथैव संस्कृतं विना भारतस्य सता नास्ति। भारतस्य संस्कृतम् एव भारतस्य संस्कृतिः। संस्कृतद्वारा एव समग्र विश्वदरबारे भारतः सुपरिचितः। अतः श्लोके लिखितमस्ति, यावत् गंगा च गोदा च यावत् विन्ध्य हिमाचलौ यावत् भारतवर्षं स्यात् तावदेव हि संस्कृतम्। संस्कृतमेव भारतस्य मातृभाषा। परन्तु दुःखस्य विषयः, यस्य देशस्य मातृभाषा एकदा संस्कृतमासीत्, अद्य तस्य देशस्य नागरिकाः संस्कृतेन वक्तुं संकोचम् अनुभवन्ति, विरोधयन्ति च, पुनः उद्घोषयन्ति संस्कृतभाषा मृता भाषा। स्वयं चिन्तयन्तु, भाषा कदापि मृता भवति वा? न, भाषा कदापि मृता न भवति। यद्यपि संस्कृतभाषा मृता, तर्हि वयं जन्मतः आरभ्य मृत्युपर्यन्तं संस्कृतभाषायाः आवश्यकता परिदृश्यते। यथा जन्मसमये जातकर्मणितः मृत्युसमये श्राद्धादिकर्मणि पर्यन्तम्। एतस्य उपरि एका लघुकथा अस्ति। कः परिवारः, तस्मिन् परिवारे एका वृद्धा माता आसीत्। तस्याः पञ्चपुत्राः नप्तारः च आसन्। परिवारः सुन्दरतया सुचारुतया चलति, परन्तु हठात् वृद्धायाः शरीरं निश्चलम् अभवत्। पुत्रः नप्तारः च वृद्धां चिकित्सालयं नीतवन्तः। चिकित्सकः वृद्धां चिकित्सां करोति, परन्तु अन्तिमे वदति वृद्धा मृता। मृतप्रमाणपत्रमपि दत्तवान्। पुत्रः नप्तारः च चिकित्सकस्य वाक्ये विश्वासं कृतवन्तः। एवं च वृद्धायाः शवम् एकस्यां कबरपेटिकायां स्थापयित्वा स्वर्गद्वारं नयन्ति शवसंस्कारं कर्तुं। परन्तु मार्गे यदा गच्छन्ति तदा कबरपेटिकातः ठक् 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 इति शब्दम् आगच्छति। सर्वे चिन्तयन्ति, वृद्धा माता तु मृता, तर्हि कथं कबरपेटिकातः ठक् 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 इति शब्दम् आगच्छति इति आलोच्य सर्वे कबरपेटिकाम् उद्घाटितवन्तः। पश्यन्ति, वृद्धा माता मृता नास्ति, सा जीविता अस्ति। वृद्धा माता वदति, रे पुत्रः, रे नप्तारः, अहं जीवितोऽस्मि, अहं जीवितोऽस्मि। परन्तु पुत्रः नप्तारः कथयन्ति, नहि, भवति मृता। कारणं चिकित्सकः कथितवान्। अतः वृद्धां बाध्यतां मारितवन्तः पुत्रः नप्तारः च। मम कथनस्य अभिप्रायः तथैव अस्माकं भारतस्य अवस्था। यदा भारते इंग्रजः आगतवन्तः तदा ते दृष्टवन्तः भारतीयाः संस्कृतं जानन्ति, अतः ते पण्डिताः। वर्तमानपि समाजे संस्कृतशिक्षकं प्रति पण्डितशिक्षक इति कथयन्ति।
यद्यपि वयम् इंग्रजः चिन्तितवन्तः यद्यपि वयं भारते शासनं कर्तुम् इच्छामः तर्हि भारतीयानां कृते मूर्खता अनिवार्यं वा अति आवश्यकी। अतः ते प्रथमम् अस्माकं शिक्षां प्रति कोठारघातं कृतवन्तः। ते उद्घोषितवन्तः, ते कथितवन्तः, रे भारतीयः संस्कृतभाषा अमृतभाषा। तर्हि वयमपि स्वीकारं कुर्मः, वयमपि स्वीकारं कृतवन्तः। आम् सत्यं संस्कृतभाषा अमृतभाषा इति। कारणम् इंग्रजाः भवन्ति चिकित्सकाः, एवं च वयं संस्कृतमातुः पुत्राः। संस्कृतं यावत् मधुरं तावत् चमत्कारम् इति नास्ति काचित् शङ्कावकाशः। कारणं संस्कृते किं नास्ति? संस्कृतवाङ्मयं द्विविधा अस्ति, यथा आध्यात्मिकं भौतिकं च। आध्यात्मिकं नाम केवलं देवस्तुतिः न, तत्र शास्त्रीयविषयाः अपि भवन्ति, यथा वेदाः, उपवेदाः, वेदाङ्गानि, पुराणानि, इतिहासः, धर्मशास्त्रं, दर्शनानि इत्यादयः। भौतिकविषयेषु विज्ञानं, सामूहिकसाहित्यं च इति त्रयः भागः। विज्ञाने तु गणितं यथा मैथमेटिक्स, भौतिकशास्त्रं फिजिक्स, रासायनिकशास्त्रं केमिस्ट्री, जीवशास्त्रं बायोलॉजी इत्यादयः। सामूहिके इतिहासे हिस्ट्री, अर्थशास्त्रम् इकोनॉमिक्स, राज्यशास्त्रं पॉलिटिक्स, भूगर्भशास्त्रं जियोलॉजी इत्यादि एतेषु विषयेषु अस्माकं पूर्वजाः लिखितवन्तः। वयं तान् मुनयः ऋषयः च कथयामः, परन्तु ते मुनयः ऋषयः न, ते तु एके वैज्ञानिकाः। इतिहास वदति भारतः पूर्वं विश्वगुरुः आसीत्, स्वर्णभूमि भारतः आसीत्, ज्ञानगुरुः देशः आसीत्। एतस्य देशस्य सर्वे जनाः पूर्वं संस्कृतेन वार्तालापं कुर्वन्ति स्म। इदानीन्तनाः गवेषकाः वदन्ति देवी पार्वती एका क्लोनशास्त्रस्य वैज्ञानिका। कारणं यदा गणेशस्य उत्पत्तिः अभवत् तदा उदरतः न, मृत्पुतलिकातः अभवत्। भगवान् शिवः एकः सर्जनवैज्ञानिकः। यदा गणेशस्य मस्तकं छेदनम् अभवत् तदा गजमस्तकं रोपणम् इति। लक्ष्मणः एक इलेक्ट्रोनिक्स् वैज्ञानिकः। कारणं लक्ष्मणरेखायाः ईदृशी शक्तिः आसीत्, बहिर्जनाः अन्तः आगन्तुं न पारयन्ति। भरद्वाज ऋषिणा प्रणीता विमानशास्त्रे 18 प्रकाराणि विमानानि वर्णितानि सन्ति इति गवेषकाः वदन्ति। अत्रोऽहं बहु प्रकारम् उदाहरणं दातुम् इच्छामि, परन्तु अधिकलेखायाः कारणात्, अधिक समय अभावात् अहम् एकमेव उदाहरणं वदामि। 1994 वर्षे अक्टोबर मासे हैदराबाद नगरे विज्ञानभारत्याः चिन्तनगोष्ठिः या आयोजिता आसीत्। तस्य समारोपस्य अल्पं संस्कृतानुवादः स्थापयामि। वस्तूनाम् अन्यसापेक्षं चलनम् इत्येषः विचारः भौतशास्त्रे अतीव प्रसिद्धः। भूमेः चतुर्पार्श्वे सूर्यः परिभ्रमणं करोति, अतः दिवारात्रिः च भवतः इति प्राचीनानां कल्पना आसीत्। परन्तु तत् न वास्तविकतया सूर्यस्य चतुर्पार्श्वे भूमिः परिभ्रमणं करोति इति 15 शतके कोपर्निकसः निरूपणं कृतवान्। गमनकाले चलतीति रेलयाने उपविष्टः वयं मार्गपार्श्वे स्थिताः वृक्षादयः चलन्ति इति भ्रमम् अनुभवामः इति। परन्तु महतः आश्चर्यस्य विषयः एषः अस्ति यत् अयं विचारः भगवान् बादरायणः महाभारते इति लिखितवान् अस्ति। यथा चलं यथा दृष्टिपथं परेति, सूक्ष्मं महत्पभिभाति, स्वरूपम् आलोचयेन च रूपं परं तथा बुद्धिपथं परेति शान्तिपर्वणि एव लिखितमस्ति। अतः रेलयाने गमनसमये स्थितः जनः निश्चलं वस्तु दृष्ट्वा तत् चलति इति भ्रमम् इति एषः कोपर्निकसः प्रणीतः इति
कथ्यमानः विचारः तस्य बहुपूर्वं महाभारते लिखितमस्ति। एनं विचारम् आर्यभट्टः अपि लिखितवान् अस्ति स्वकीय ग्रन्थे। अतः श्लोको यथा अनुलोम गति नैष्ठि पश्यन्ति चलं विलोमं महत् अचलानि वाति तद्वत् समपश्चिममानि लक्ष्याम्। आर्यभट्टीय गोल अध्याय लिखितमस्ति। कौतुकस्य विषयः एषः अस्ति यत् 15 शतके पाश्चात्यदेशे कोपर्निकसः यं विचारं निरूपणं कृतवान् इति आधुनिकाः अनुभवन्ति, परन्तु तं विचारं सहस्रवर्षेभ्यः पूर्वमेव भारतीयाः वैज्ञानिकाः प्रतिपादितवन्तः इति नास्ति काचित् शङ्का। 1863 मसीहायां मे मासस्य 8 तारिखायाम् अमेरिकायां कंप्यूटर सम्मेलनी मध्ये वैज्ञानिकाः उद्घोषितवन्तः कंप्यूटर निमित्तम् उपयुक्त भाषा एव संस्कृत भाषा इति। तथापि भारतीयाः अनुभवन्ति संस्कृत पठनेन लाभः नास्ति। या भाषा एकदा भारतस्य कथित भाषा आसीत्, वर्तमानं तस्मिन् भारते एव संस्कृतं पठितुं संस्कृत प्रचारः भवति। अथ च विदेशे अधिकं संस्कृतम् आदरयन्ति, सम्मानं कुर्वन्ति च इति भारतीयानां लज्जाकरविषयः। इदानीमपि ऑक्सफोर्ड, हार्वर्ड, जर्मन प्रभृतयः विश्वविद्यालयेषु संस्कृतं पठन्ति, गवेषणां च कुर्वन्ति। गेटे, यून्टर्रिच्, मैकडॉनेल्, विल्सन जोन्स् प्रभृतयः वैदेशिकाः संस्कृतपण्डिताः आसन्। वर्तमानेऽपि बहु वैज्ञानिकाः संस्कृतं पठितुं भारतम् आगच्छन्ति, परन्तु धन्याः भारतस्य संस्कृतपुत्राः, संस्कृतमातुः पुत्राः। पुरातनकाले यदा भारते नालन्द, तक्षशिला, नवदीप प्रभृतयः विश्वविद्यालयाः आसन्, इतिहासः वदति तस्मिन् समये भारतस्य जनसंख्या बहु अल्पाः। तथापि इतिहासकाराः वदन्ति नालन्द विश्वविद्यालये आचार्याणां संख्या 200 इति। तस्मिन् समये भारते केवलं संस्कृतभाषा आसीत्। तस्मिन् समये वैदेशिकाः भारतम् आगच्छन्ति स्म ज्ञानग्रहणं कर्तुं, संस्कृतं पठितुम्, एवं च स्वयं गौरवान्विताः अनुभवन्ति। तस्मिन् समये भारतः ज्ञानगुरुः, विश्वगुरुः, शक्तिशाली, धनशाली राष्ट्रः च आसीत्। परन्तु विनाशकाले विपरीत बुद्धिः इति न्यायेन वर्तमानं विपरीतः। सर्वेषां लक्ष्यं केवलं टका धर्म, टका कर्म, टका हि परमं तपः। पुरातनकाले भारत धनशाली, शक्तिशाली च आसीत्। वर्तमानं वैदेशिकराष्ट्रः शक्तिशाली, धनशाली च अस्ति। पूर्वं वैदेशिकाः भारतम् आगच्छन्ति, गौरवान्विताः अनुभवन्ति, ज्ञानग्रहणं कुर्वन्ति च। पूर्वं भारते संस्कृतभाषा आसीत्, वर्तमानं विपरीतः। विदेशे संस्कृतस्य आदरः भवति। मम लेखनस्य उद्देश्यः केवलं संस्कृतं पठन्तु, अन्याः भाषाः न पठन्तु इति तथा न। वर्तमान युगे कंप्यूटर, इंग्लिश, अन्याः विषयाः अपि आवश्यकाः भवन्ति, परन्तु तेन सह यदि संस्कृतस्य ज्ञानं भविष्यति चेत् वयं पुरातनं भारतस्य वैज्ञानिकानां पुस्तकं गवेषणां कर्तुं पारयामः, गवेषणां कर्तुं शक्नुमः, एवं च भारतं विश्वदरबारेण पुनः विश्वगुरुं करिष्यामः इति नास्ति काचित् शङ्का। सर्वेषां भारतीयानां कृते अन्तिमे मम निवेदनमस्ति, नालन्दा, तक्षशिलाः सदृशाः विश्वविद्यालयाः पुनरपि भवन्तु इति मम आशा। एकैकपि भारतीयाः संस्कृतज्ञाः एकस्य शास्त्रस्य उपरि पारङ्गताः, दक्षाः भूत्वा प्रसारं, गवेषणां च कुर्वन्तु इति मम अपेक्षा। भारतमाता पुनरपि जगद्गुरुस्थानं प्राप्नोति इति मम अभिलाषः। कारणं वयं जानीमः संस्कृतं यावत् मधुरं तावत् चमत्कारम् अस्ति। तर्हि आगच्छन्तु हे मम संस्कृतमातुः अमृतपुत्रः, विश्वस्य हिताय, देशस्य शोभाय, समाजस्य मङ्गलाय,
संस्कृतं पठितुं संकल्प करिष्यामः। पठामि संस्कृतं नित्यं, वदामि संस्कृतं सदा, ध्यायामि संस्कृतं सम्यक्, वन्दे संस्कृतमातरम्। संस्कृतस्य कृते जीवः, संस्कृतस्य कृते मनः, आत्मनम् आहूतं मन्ये, वन्दे संस्कृतमातरम्, वन्दे संस्कृतमातरम्, वन्दे संस्कृतमातरम्। नमो नमः। जयतु संस्कृतं, जयतु भारतम्।